विश्वे देवः अदितिः पञ्चजनः अर्तिर्जातो वर्धित्यनित्यम् ॐ द्यौः शान्तिरन्तरिक्षगं शान्तिः पृथिवी शान्तिरापः शान्तिरोषधय शान्तिः वनस्पतयः शान्तिर्विश्वे देव शान्तिर्ब्रह्म शान्तिः सर्वं शान्ति शान्तिरेव शान्ति सामा शान्तिरेधे यतोज्जता समीहसे ततो नो अभयं गुरुः सन्नः कुरु प्रजाभ्यो भयं नः पशुभ्यः ॐ गणानां त्वा गणपतिवं हवामहे प्रियाणां त्वा प्रियपतिवं हवामहे निधीनां त्वा निधिपतिवं हवामहे वसो ममो आहमजानि गर्भधमा त्वमजाशिर्वधम्मा ॐ अम्बिके अम्बालिके नमानयति गशनः सचस्वकाः सुभद्रिकां कां पीतवासिनीम् ॐ वक्रतुण्ड महाकाय सूर्यकोटिसमप्रभ निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा कृष्णाय वासुदेवाय देवकी नन्दनाय च नंद गोपकुमाराय गोविंदाय नमो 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 ब्रह्मण देवाय गो ब्राह्मण हिताय च जगद्धिताय कृष्णाय गोविंदाय नमो नमः अखंडमंडलाकार व्याप्तं येन चराचरम् तत्पदं दर्शितं येन तस्मै श्री गुरुवे नमः ध्यानमूलं गुरुमूर्ति पूजामूलं गुरुपदं मंत्रमूलं गुरुवाक्यं मोक्षमूलं गुरुः कृपा गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरः गुरुः साक्षात् परब्रह्म तस्मै श्री गुरुवे नमः ॐ माल्यादीन् सुगन्धि मालित्यादीनि प्रभो मया हृतानि पुष्पाणि पूजार्थं प्रतिगृहीयताम् आदित्याय सोरुद्रं विश्वे देवावतुराः तिलकान्ते प्रवक्ष्यामि धर्मकामार्थसिद्धये ॐ येन यज्ञमय दन्तदेवास्थानि धर्माणि प्रथमान्यासन्नः ते हनाकं महिमानः सचक्र यत्र पूर्वै साध्या सन्ति देवाः नानासुगन्धपुष्पाणि यथा कालौघवानि च पुष्पाञ्जलिर्मया दत्त ग्रहाण परमेश्वर बोले व्यास भगवान की जय वृंदावन बिहारी लाल की जय।